ఇలా ఊపినప్పుడు ఆ పనస ఏదైతే ఉందో దాన్ని సాగొట్టాడు. ఓం ఓం శ్రీ గురుభ్యో నమః. హరి ఓం. ఉదేనం ఏనముత్తరాం ఉత్తరాన్నయా ఉత్తరామిత్యుతోత్తరాం నయేతి ఇతి సమిధః సమిధ ఆ సమిధ ఇతి సంఇధః ఆదధాతి దధాతి యథా యథా జనం జనయతే యతే వసం అవసం కరోతి కరోతి తాదృక్ తాదృకేవ ఏవ తత్ తత్తిస్రః తిస్రః ఆదధాతి దధాతి త్రివృత్ త్రివృద్వై త్రివృదితి త్రివృత్ వా అగ్నిః అగ్నిర్యావాన్ యావానేవ ఏవాగ్నిః అగ్నిస్తస్మై తస్మై భాగధేయం భాగధేయం కరోతి భాగధేయమితి భాగధేయం కరోత్యౌదంబరీః ఔదంబరీర్భవంతి భవంత్యూర్ధ్వై వా ఉదుంబరః ఉదుంబర ఊర్జం ఊర్జమేవ ఏవాస్మై అస్మా అపి అపి దధాతి దధాత్యుత్ ఉదు ఉత్వా త్వా విశ్వే విశ్వే దేవాః దేవా ఇతి ఇత్యాహ ఆహ ప్రాణాః ప్రాణా వై ప్రాణా ఇతి ప్రాణాః వై విశ్వే విశ్వే దేవాః దేవాః ప్రాణైః ప్రాణైరేవ ప్రాణైరితి ప్రాణైః ఏవైనం ఏనముత్ ఉద్యచ్చతే యచ్చతేऽగ్నే అగ్నే భరంతు భరంతు చిత్తిభిః చిత్తిభిరితి చిత్తిభిరితి చిత్తిభిః ఇత్యాహ ఆహయస్మై యస్మా ఏవ ఏవైనం ఏనం చిత్తాయ చిత్తాయోద్యచ్చతే ఉద్యచ్చతే తేన ఉద్యచ్చత ఇత్యుతో యచ్చతే తేనైవ ఏవైనం ఏన కోసం సమర్థయతి అర్థయతి పంచ పంచదిశః దిశో దైవీః దైవీర్యజ్ఞం యజ్ఞమవంతు అవంతు దేవీః దేవీరితి ఇత్యాహ ఆహ దిశః దిశో హి హ్యేషః ఏషో నో అనుప్రస్యవతే ప్రస్యవతే ప్రస్యవత ఇతి ప్రాచ్యవతే అపామతిం అమతిం దుర్మతిం దుర్మతిం బాధమానాః దుర్మతిమితి దుఃమతిం బాధమానా ఇతి ఇత్యాహ ఆహ రక్షసాం రక్షసామపహత్యై అపహత్యై రాయః అపహత్యా ఇత్యపహత్యై రాయస్పోషే పోషే యజ్ఞపతిం యజ్ఞపతిమా భజంతి యజ్ఞపతిమితి యజ్ఞపతిం
आभजन्तीरिति आभजन्तीरित्या भजन्तीः इत्याह आह पशवः पशवो वै वै रायः रायस्पोषः पोषः पशून् पशूनेव एवाव अवरुन्धे रुन्धे षड्भिः षड्भिर्हरति षड्भिरिति षड्भिः हरति षड् षड्वै ऋतवः ऋतव ऋतुभिः ऋतुभिरेव ऋतुभिरित्यऋतुभिः एवैनम् येन गो हरति हरति द्वे द्वे परिगृह्यवती द्वे इति द्वे परिगृह्यवती भवतः परिगृह्यवती इति परिगृह्यवती भवतो रक्षसाम् रक्षसामपहत्यै अपहत्यै सूर्यरश्मिः अपहत्या इत्यपहत्यै सूर्यरश्मिर्हरिकेशः सूर्यरश्मिरिति सूर्यरश्मिः हरिकेशः पुरस्तात् हरिकेश इति हरिकेशः पुरस्तादिति इत्याह आह प्रसूत्यै प्रसूत्यै ततः प्रसूत्यादिति प्रासूत्यै ततः पावकाः पावका आशिषः आशिषो नः आशिष इत्याशिषः नो जुषन्ताम् जुषन्तामिति इत्याह आहान्नम् अन्नम् वै वै पावकः पावकोऽन्नम् अन्नमेव एवाव अवरुन्धे रुन्धे देवासुराः देवासुराः संयत्ताः देवासुरा इति देवा असुराः संयत्ता आसन् संयत्ता इति संयत्ताः आसन्ते ते देवाः देवा एतदप्रतिरथम् अप्रतिरथमपश्यन् अप्रतिरथमित्यप्रतिरथम् अपश्यन्तेन तेन वै वै ते प्रति अप्रत्यसुरान् असुरान् अजयन् अजयन्तत् तदप्रतिरथस्य अप्रतिरथस्याप्रतिरथत्वम् अप्रतिरथस्येत्यप्रतिरथस्य अप्रतिरथत्वं यत् अप्रतिरथत्वमित्यप्रतिरथत्वम् यदप्रतिरथम् अप्रतिरथम् द्वितीयः अप्रतिरथमित्यप्रतिरथम् द्वितीयो होता होतान्वाः अन्वाः प्रति अन्वाहेत्यनो आह अप्रत्येव एव तेन तेन यजमानः यजमानो भ्रातृव्यान् भ्रातृव्यान् जयति जयत्यथो अथो अनभिजितम् अथो इत्यथो अनभिजितमेव अनभिजितमित्यनभिजितम् अभिजयति जयति दशर्चम् दशर्चम् भवति दशर्चमिति दशार्चम् भवति दशाक्षरा दशाक्षरा विराट् दशाक्षरेति दशाक्षरा विराट्
अनयोः विधृता विधिविधृतौ अनयोर्लोकयोः लोकयोर्विधृत्यै विधृत्या अथो विधृत्या इति विधृत्यै अथो दशाक्षरा अथो इत्यथो दशाक्षरा विराट दशाक्षरेति दशाक्षरा विराडन्नम् विराडिति विराड अन्नम् विराड विराट विराजी विराडिति विराड विराज्येव विराजीति विराजी एवान्नाद्ये अन्नाद्ये प्रति अन्नाद्य इत्यन्नाद्ये प्रतिष्ठति तिष्ठत्यसत् असदिव इव वै वा अन्तरिक्षम् अन्तरिक्षमन्तरिक्षम् अन्तरिक्षमिव इवाग्नेद्धम् आग्नेद्धमाग्नेद्धे आग्नेद्धमित्याग्ने इध्रम् आग्नेद्धेष्मानम् आग्नेद्ध इत्याग्ने इध्रे अस्मानन्ने निरधाति रधाति सत्त्वाय सत्त्वायत्वाभ्याम् सत्त्वायेति सतोत्वाय द्वाभ्याम् प्रतिष्ठित्यै प्रतिष्ठित्यै विमानः प्रतिष्ठित्यादिति प्रतिष्ठित्यै विमान एषः विमान इति विमानः एष दिवः दिवो मध्ये मध्य आस्ते आस्त इति इत्याह आहवि एव एवैतया एतया मिमीते मिमीते मध्ये मध्ये निहः दिवो निहितः निहितः पृष्णिः निहित इति निहितः पृष्णिरस्मा अस्मेति इत्याह आहान्नम् अन्नम् वै वै पृष्णिः पृष्ण्यन्नम् अन्नमेव एवाव अवरुन्धे रुन्धे चतसृभिः चतसृभिरा चतसृभिरिति चतसृभिः आपुच्छाद् पुच्छादेति एति चत्वारि चत्वारि छन्दागुंसि छन्दागुंसि छन्दोभिः छन्दोभिरेव छन्दोभिरिति छन्दःभिः एरेन्द्रम् इन्द्रम् विश्वाः विश्वा अविवृधन् अविवृधन्निति इत्याह आहवृद्धिम् वृद्धिमेव एवोपावर्तते उपावर्तते वाजानाम् उपावर्तत इत्युपा आवर्तते वाजानागो सत्पतिम् सत्पतिम् पतिम् सत्पतिमिति सत्पतिम् पतिमिति इत्याह आहान्नम् अन्नम् वै वै वाजः वाजोन्नम् अन्नमेव एवाव अवरुन्धे रुन्धे सुम्नहोः सुम्नहोर्यज्ञः सुम्नहोरिति सुम्नहोः यज्ञो देवागो आच च वक्षत वक्षदिति इत्याह आह प्रजा
प्रजा वै प्रजेति प्राजा वै पशवः पशवः सुम्नम् सुम्नम् प्रजामेव प्रजामिति प्राजाम् एव पशूनात्मन् आत्मन् धत्ते यक्षदग्निः अग्निर्देवः देवो देवान् देवागु आजा च वक्षत् वक्षदिति इत्याह स्वराकृत्यै वाजस्य स्वराकृत्या इति स्वराकृत्यै वाजस्य मा प्रसवेन प्रसवेनोद्ग्राभेण प्रसवेनेति प्रसवेन उद्ग्राभेणेत्युद्ग्राभेण उदग्रभीत् अग्रभीदिति इत्याह असौ वै वा आदित्यः उद्यन्नुद्ग्राभः उद्यन्नित्युदोयन् उद्ग्राभ एषः उद्ग्राभ इत्युदोग्राभः एष निम्रोजन्निग्राभः निम्रोजन्निति निम्रोजन्नो निग्राभो ब्रह्मणा निग्राभ इति निग्राभः ब्रह्मणैव आत्मानमुद्गृह्णाति ब्रह्मणा उद्गृह्णातीत्युद्गृह्णाति ब्रह्मणा भ्रातृव्यम् निगृह्णाति गृह्णाति प्राचीमनो अनुप्रदिशम् प्रदिशमिति प्रादिशम् प्रेहि विद्वानिति इत्याह आह देवलोकमिति देवलोकम् एवैतया एतयोपावर्तते क्रमध्वम् उपावर्तत इत्युपावर्तते क्रमध्वमग्निना नागमिति इत्याह आहेमा इमानेव एवैतया लोकान् क्रमते पृथिव्या उदन्तरिक्षमा आरुहमिति इत्याह आहेमा इमानेव एतया लोकान् समारोहति सुवः समारोहतीति आरोहति सुवर्यन्तः यन्तो नापेक्षन्ते ईक्षन्त इति इत्याह आह सुवर्गमिति सुवहगम् एवैतया लोकमेति एत्यग्रे अग्ने प्रेहि इह प्रथमो
देवयताम् देवयतामिति देवयतामिति देवयताम् इत्याह आहोभयेषु उभयेष्वेव एवैतया एतया देवमनुष्येषु देवमनुष्येषु चक्षुः देवमनुष्येष्विति देव मनुष्येषु चक्षुर्दधाति दधाति पञ्चभिः पञ्चभिरिति पञ्चाभिः अधिक्रामति क्रामति पाङ्क्तः पाङ्क्तो यज्ञः यज्ञो यावानो यावादेव एव यज्ञः यज्ञस्तेन तेन सह सुवर्गम् सुवर्गम् लोकम् सुवर्गमिति सुवहगम् लोकमेति न दोषासेति पुरोनुवाक्यामनु पुरोनुवाक्यामिति पुरः अनुवाक्याम् अन्वाः आह प्रत्या अग्ने अग्ने सहस्राक्षेति सहस्राक्षेति सहस्राक्ष इत्याह आह सहस्रः सहस्रः प्रजापतिः प्रजापतिः प्रजापतेः प्रजापतिरिति प्रजापतिः प्रजापतेराज्ञै प्रजापतेरिति प्रजापतेः आज्ञै तस्मै ते विधेम विधेम वाजाय स्वाहा स्वाहेति इत्याह आहान्नम् अन्नम् वै वाजः वाजोन्नम् अन्नमेव एवाव अवरुन्धे रुन्धे दग्धः दग्धः पूर्णामौदुम्बरीम् स्वयमातुर्णायाम् जुहोति स्वयमातुर्णायामिति स्वयम् आतुर्णायाम् जुहोत्योर्वै वै दध्योरुदुम्बरः उदुम्बरोऽसौ असौ स्वयमातुर्णामुष्याम् स्वयमातुर्णेति स्वयम् आतुर्णा अमुष्यामेव एवोर्जम् ऊर्जम् दधाति तस्मादमुतः अर्वाचीमूर्जम् उपजीवामः जीवामस्त्रिसृभिः साधयति तिसृभिरिति तिसृभिः साधयति त्रिवृद्वै त्रिवृदिति त्रिवृद् वा अग्निः अग्निर्यावानो यावानेव एवाग्निः अग्निस्तम् तम् प्रतिष्ठाम् गमयति प्रतिष्ठामिति प्रतिष्ठाम् गमयति प्रेद्धः प्रेद्धो अग्ने प्रेद्ध इति प्राइद्धः अग्ने वीरिः पुरः पुरोरा
एषा वै सूर्मी कर्णकावती कर्णकावत्येतया कर्णकावतीति कर्णकावती एतयाः हस्मा स्म वै देवा असुराणागो शततरुहागुस्त्रुगो हन्ति शततरुहानिति शततरुहान् तृगो हन्ति एतया समिधमादधाति समिधमिति इदम् आदधाति वज्रम् आदधातीत्यादधाति वज्रमेव एतच्छतघ्नीम् यजमानः शतघ्नीमिति शताघ्नीम् यजमानो भ्रातृव्याय प्रहरति हरति स्तुत्या अचम्बट्कारम् विधेम अचम्बट्कारमित्यचम्बट्कारम् विधेमते हे परमे जन्मन्नग्ने अग्न इति वैगङ्गतीमा आदधाति तथा भा एवा अवरुन्धे रुन्धे ताम् पागो सवितुर्वरेण्यस्य चित्रामिति शमीमयी गोशान्ति शमीमयीमिति शमीमयी शान्त्या अग्निर्वा हवै वा अग्निचितम् दुहे अग्निचितमित्यग्निचितम् दुहे अग्निचिद्वा अग्निचिदित्यग्निचिद् अग्निम् दुहेताम् तागो सवितुर्वरेण्यस्य चित्रामिति इत्याह आहैषः एष वै वा अग्नेर्दोहस्तम् तस्य अस्य कण्वः कण्व एव श्रायसो अवेत्तेन स्मैनम् एनमूसः सदुहे यदेतया समिधमादधाति समिधमिति इदम् आदधात्यग्निचित् आदधातीत्यादधाति अग्निचिदेव अग्निचिदित्यग्निचित् एव तत् तदग्निम् दुहे सप्तति हे अग्ने समिधः समिध इति इधः सप्तजिह्वाः इत्याह आह सप्तैव अस्य साप्तानि प्रीणाति पूर्णया जुहोति पूर्णः
प्रजापतिरिति प्रजापतिः प्रजापतिराप्ये प्रजापतिरिति प्रजापतेः आत्तेन्योनया न्योनया जुहोति न्योनयेतिनि ओनया जुहोति न्योनात् न्योनाद्धि न्योनादितिनि ओनात् हि प्रजापतिः प्रजापतिः प्रजाः प्रजापतिरिति प्रजापतिः प्रजा असृजत प्रजा इति प्रजाः असृजत प्रजानाम् प्रजानागो सृष्ट्यै प्रजानामिति प्रजानाम् सृष्ट्या अग्निः अग्निर्देवेभ्यः देवेभ्यो निलायत निलायत सः सदिशः दिशो नो अनुप्राविशद अविशज्जुह्वद जुह्वन्मनसा मनसा दिशः दिशो ध्यायेत् ध्यायेद्दिग्भ्यः दिग्भ्य एव दिग्भ्य इति दिगोभ्यः एवैनम् एनमव अवरुन्धे रुन्धे दग्धा दग्धा पुरस्ताद् पुरस्ताज्जुहोति जुहोत्याज्येन आज्येनोपरिष्टात् उपरिष्टात् तेजः तेजश्च चैव एवास्मै अस्मा इन्द्रियम् इन्द्रियम् च समीची समीची दधाति समीची इति समीची तथा द्वादशकपालः द्वादशकपालो वैश्वानरः द्वादशकपाल इति द्वादश कपालः वैश्वानरो भवति भवति द्वादश द्वादश मासाः मासाः संवत्सरः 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 संवत्सर इति संवत्सरः संवत्सरोऽग्निः संवत्सर इति संवत्सरः अग्निर्वैश्वानरः वैश्वानरः साक्षात् साक्षादेव साक्षादिति साक्षात् एव वैश्वानरम् वैश्वानरमव अवरुन्धे रुन्धे यत् यत्प्रयाजानो याजान् प्रयाजानो याजान् कुर्यात् प्रयाजानो याजानिति प्रयाजानो याजान् कुर्यात् विगस्तिः विगस्तिः सा विगस्तिरिति विगस्तिः सा यज्ञस्य यज्ञस्य दर्विहोमम् करोति दर्विहोममिति दर्विहोमम् करोति यज्ञस्य यज्ञस्य प्रतिष्ठित्यै राष्ट्रम् प्रतिष्ठित्या इति प्रतिष्ठित्यै राष्ट्रम् वै वैश्वानरः वैश्वानरो विन्मरुतः मरुतो वैश्वानरम् वैश्वानरमो हुत्वा हुत्वा मारुतान् जुहोति जुहोति राष्ट्रे राष्ट्र एव विषमनो अनुबध्नाति बध्नात्युच्चैः
वैश्वानरस्य आश्रावयति श्रावयत्युपागुंषु मारुतान् उपागुष्वित्युपागुंषु मारुतान् जुहोति तस्मात् राष्ट्रम् विषमनु अनुबध्नाति वैश्वानरस्य आश्रावयति श्रावयत्युपागुंषु मारुतान् उपागुष्वित्युपागुंषु मारुतान् जुहोति राष्ट्र एव विषमनु अतिवदति मारुताः भवन्ति मरुतः मरुतो वै देवानां विषो देवविषेनैव देवविषेनेति देवविषेन एवास्मै मनुष्यविषमिति मनुष्यविषम् रुन्धे सप्त भवन्ति सप्तगणा वै सप्तगणा इति सप्तगणाः वै मरुतो गणशः गणश इति गणाशः एव विषमव अवरुन्धे रुन्ध इति रुन्धे कान्ताय कल्याणनिधये